श्री एकदंत शरणागति स्तोत्रम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममाइनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजाम। अनन्तचिद्रूपमयं गणेश मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजाम। समाधिसंस्थं हृदि योगिनाम्यं प्रकाशरूपेण विभातमेतं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजाम। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजाम। त्वदीयवीर्येण समर्थभूत स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजाम। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजाम। ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजाम। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजाम। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्रमनन्तमाद्यं तमेकदन्तं शरणं व्रजाम। तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजाम। त्वदाज्ञया तेन त्वया हृदि स्थं त्वया सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजाम। तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजाम। सदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजाम। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजाम। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजाम। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजाम। यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजाम। यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजाम। यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजाम। यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजाम। सुयोगिनो योगबलेन साध्यं
प्रकुर्वते कः स्तवनेन स्तौते अतः प्रणामेन सुसिद्धिदोस्तो तमेकदन्तं शरणं व्रजाम। गृत्समद उवाच एवं स्तुत्वा गणेशानं देवाः स मुनयः प्रभुं तूष्णीं भावं प्रपद्यैव ननृतुर्हर्षसंयुताः। स तानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सऋषिगणाः किल वरदं भो वृणुतवो दास्यामि मनसीप्सितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देह सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम्। एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजाम। अनन्तचिद्रोपमयं गणेश मभेदभेदादिविहीनमाद्यम् हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजाम। समाधिसंस्थं हृदि योगिनाम्यं प्रकाशरूपेण विभातमेतं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजाम। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजाम। त्वदीयवीर्येण समर्थभूत स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजाम। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजाम। ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजाम। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजाम। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्रमनन्तमाद्यं तमेकदन्तं शरणं व्रजाम। तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजाम। त्वदाज्ञया तेन त्वया हृदि स्थं त्वया सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजाम। तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजाम।
सदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यम् धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामा त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामा त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामा यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामा यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यम् यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजामा यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामा यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामा यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामा सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौते अतः प्रणामेन सुसिद्धिदोस्तो तमेकदन्तं शरणं व्रजामा गृत्समद उवाच एवं स्तुत्वा गणेशानं देवाः स मुनयः प्रभुं तूष्णीं भावं प्रपद्यैव नन्दतुर्हर्षसंयुताः स तानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सरिषिगणाः किल वरदं भो वृणुतवो दास्यामि मनसि स्थितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देह सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम् एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामा अनन्तचिद्रोपमयं गणेश मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामा समाधिसंस्थं हृदि योगिनाम्यं प्रकाशरूपेण विभातमेतं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामा स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै
तमेकदन्तं शरणं व्रजाम त्वदीयवीर्येण समर्थभूत स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजाम स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजाम ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजाम तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजाम ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्रमनन्तमाद्यं तमेकदन्तं शरणं व्रजाम तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजाम त्वदाज्ञया तेन त्वया हृदि स्थं त्वया सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजाम तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजाम सदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजाम त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजाम त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजाम यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजाम यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजाम यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजाम यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजाम यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजाम सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौते अतः प्रणामेन सुसिद्धिदोस्तो तमेकदन्तं शरणं व्रजाम गृत्समद उवाच एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तूष्णीं भावं प्रपद्यैव ननृतुर्हर्षसंयुताः सतानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सरिषिगणाः किल वरदं भो वृणुतवो दास्यामि मनसि स्थितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देह सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै
दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकम् मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम् एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममाइनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजाम अनन्तचिद्रोपमयं गणेश मभेदभेदादिविहीनमाद्यम् हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजाम समाधिसंस्थं हृदि योगिनाम्यं प्रकाशरूपेण विभातमेतं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजाम स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजाम त्वदीयवीर्येण समर्थभूत स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजाम स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजाम ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजाम तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजाम ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्रमनन्तमाद्यं तमेकदन्तं शरणं व्रजाम तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजाम त्वदाज्ञया तेन त्वया हृदि स्थं त्वया सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजाम तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजाम सदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजाम त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजाम त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजाम यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजाम यदाज्ञया देवगणादिविस्था
ददन्ति वै कर्मफलानि नित्यम् यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजाम यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजाम यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजाम यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजाम सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तो तमेकदन्तं शरणं व्रजाम गृत्समद उवाच एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तूष्णीं भावं प्रपद्यैव ननृतुर्हर्षसंयुताः सतानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदं भो वृणुतवो दास्यामि मनसि स्थितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम् एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजाम अनन्तचिद्रोपमयं गणेश मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजाम समाधिसंस्थं हृदि योगिनाम्यं प्रकाशरूपेण विभातमेतं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजाम स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजाम त्वदीयवीर्येण समर्थभूत स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजाम स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजाम ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजाम तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजाम
ततस्त्वया प्रेरित केन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्रमनन्तमाद्यं तमेकदन्तं शरणं व्रजाम तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजाम त्वदाज्ञया तेन त्वया हृदि स्थं त्वया सुसृष्टं जगदंशरूपं विभिन्न जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजाम तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजाम सदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजाम त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजाम त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजाम यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजाम यदाज्ञया देवगणादिविष्ठा ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजाम यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजाम यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजाम यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजाम सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौते अतः प्रणामेन सुसिद्धिदोस्तो तमेकदन्तं शरणं व्रजाम गृत्समद उवाच एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तूष्णीं भावं प्रपद्यैव नन्दतुर्हर्षसंयुताः स तानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदं भो वृणुतवो दास्यामि मनसि स्थितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देह सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम् एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च
देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजाम अनन्तचिद्रोपमयं गणेश मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजाम समाधिसंस्थं हृदि योगिनाम्यं प्रकाशरूपेण विभातमेतं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजाम स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजाम त्वदीयवीर्येण समर्थभूत स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजाम स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजाम ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजाम तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजाम ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्रमनन्तमाद्यं तमेकदन्तं शरणं व्रजाम तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजाम त्वदाज्ञया तेन त्वया हृदि स्थं त्वया सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजाम तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजाम सदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजाम त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजाम त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजाम यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजाम यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजाम यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजाम यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजाम यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजाम सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौते
अतः प्रणामेन सुसिद्धिदोस्तो तमेकदन्तं शरणं व्रजाम। गृत्समद उवाच एवं स्तुत्वा गणेशानं देवाः स मुनयः प्रभुं तूष्णीं भावं प्रपद्यैव नन्दतुर्हर्षसंयुताः। स तानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सरिषिगणाः किल वरदं भो वृणुतवो दास्यामि मनसि स्थितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देह सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम्। एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजाम। अनन्तचिद्रोपमयं गणेश मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजाम। समाधिसंस्थं हृदि योगिनाम्यं प्रकाशरूपेण विभातमेतं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजाम। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजाम। त्वदीयवीर्येण समर्थभूत स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजाम। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजाम। ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजाम। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजाम। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्रमनन्तमाद्यं तमेकदन्तं शरणं व्रजाम। तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजाम। त्वदाज्ञया तेन त्वया हृदि स्थं त्वया सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजाम। तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजाम। सदेव सृष्ट्वा प्रकृतिस्वभावात्
तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामा त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामा त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामा यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामा यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजामा यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामा यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामा यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामा सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तो तमेकदन्तं शरणं व्रजामा गृत्समद उवाच एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तूष्णीं भावं प्रपद्यैव नन्दृतुर्हर्षसंयुताः स तानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदं भो वृणुतवो दास्यामि मनसि स्थितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देह सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम् एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च श्रीमुद्गलपुराणे एकदन्तशरणागतिस्तोत्रम् श्री एकदन्तार्पणमस्तु। ॐ श्री एकदन्ताय नमः।